श्री विष्णु स्तोत्रम् किम् नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविंदं पुंडरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुंठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुणध्वजं अनंतं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्या मेकादश्यां तथैव च संध्याकाले स्मरेन्नित्यं प्रातः काले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविंदं पुंडरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुंठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुणध्वजं अनंतं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्या मेकादश्यां तथैव च संध्याकाले स्मरेन्नित्यं प्रातः काले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते किं नु नाम सहस्राणि जपते च पुनः पुनः यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं गोविंदं पुंडरीकाक्षं माधवं मधुसूदनं पद्मनाभं सहस्राक्षं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुंठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुणध्वजं अनंतं कृष्णगोपालं जपतो नास्ति पातकं गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः अमायां वा पौर्णमास्या मेकादश्यां तथैव च संध्याकाले स्मरेन्नित्यं प्रातः काले तथैव च मध्याह्ने च जपे नित्यं
सर्व पापैः प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः, यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं, गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमालिं हलायुधं, गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदांगं गरुणध्वजं, अनंतं कृष्णगोपालं जपतो नास्ति पातकं, गवां कोटिप्रदानस्य अश्वमेधशतस्य च, कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्या मेकादश्यां तथैव च, संध्याकाले स्मरे नित्यं प्रातः काले तथैव च, मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः, यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं, गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमालिं हलायुधं, गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदांगं गरुणध्वजं, अनंतं कृष्णगोपालं जपतो नास्ति पातकं, गवां कोटिप्रदानस्य अश्वमेधशतस्य च, कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्या मेकादश्यां तथैव च, संध्याकाले स्मरे नित्यं प्रातः काले तथैव च, मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः, यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं, गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमालिं हलायुधं, गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदांगं गरुणध्वजं, अनंतं कृष्णगोपालं जपतो नास्ति पातकं, गवां कोटिप्रदानस्य अश्वमेधशतस्य च, कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्या मेकादश्यां तथैव च, संध्याकाले स्मरे नित्यं प्रातः काले तथैव च,
मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः, यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं, गोविंदं पुंडरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमालिं हलायुधं, गोवर्धनं ऋषिकेशं वैकुंठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदांगं गरुणध्वजं, अनंतं कृष्णगोपालं जपतो नास्ति पातकं, गवां कोटिप्रदानस्य अश्वमेधशतस्य च, कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्या मेकादश्यां तथैव च, संध्याकाले स्मरे नित्यं प्रातः काले तथैव च, मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः, यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं, गोविंदं पुंडरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमालिं हलायुधं, गोवर्धनं ऋषिकेशं वैकुंठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदांगं गरुणध्वजं, अनंतं कृष्णगोपालं जपतो नास्ति पातकं, गवां कोटिप्रदानस्य अश्वमेधशतस्य च, कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्या मेकादश्यां तथैव च, संध्याकाले स्मरे नित्यं प्रातः काले तथैव च, मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः, यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं, गोविंदं पुंडरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमालिं हलायुधं, गोवर्धनं ऋषिकेशं वैकुंठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदांगं गरुणध्वजं, अनंतं कृष्णगोपालं जपतो नास्ति पातकं, गवां कोटिप्रदानस्य अश्वमेधशतस्य च, कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्या मेकादश्यां तथैव च, संध्याकाले स्मरे नित्यं
प्रातः काले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः, यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं, गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमालिं हलायुधं, गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदांगं गरुणध्वजं, अनंतं कृष्णगोपालं जपतो नास्ति पातकं, गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्या मेकादश्यां तथैव च संध्याकाले स्मरेन्नित्यं प्रातः काले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते। किं नु नाम सहस्राणि जपते च पुनः पुनः, यानि नामानि दिव्यानि तानि चाचक्ष्व केशवः। मत्स्यं कूर्मं वराहं च वामनं च जनार्दनं, गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं, पद्मनाभं सहस्राक्षं वनमालिं हलायुधं, गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं, विश्वरूपं वासुदेवं रामं नारायणं हरिं, दामोदरं श्रीधरं च वेदांगं गरुणध्वजं, अनंतं कृष्णगोपालं जपतो नास्ति पातकं, गवां कोटिप्रदानस्य अश्वमेधशतस्य च कन्यादानसहस्राणां फलं प्राप्नोति मानवः। अमायां वा पौर्णमास्या मेकादश्यां तथैव च संध्याकाले स्मरेन्नित्यं प्रातः काले तथैव च मध्याह्ने च जपे नित्यं सर्वपापैः प्रमुच्यते। इति श्री विष्णुस्तोत्रं सम्पूर्णम्।